कठिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तदैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वरूपे श्रीभगवानुवाच श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्वेत्त्वदन्येन न दृष्टपूर्वम् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञैर्न यथैर्न दानैः न च क्रियाभिर्न तपोभिरुग्नैः न वेदयज्ञाध्ययनेन दानैः न च क्रियाभिर्न तपोभिरुग्नैः एवं रूपस्यैक्य अहं मृलोके दृष्ट्वं त्वदन्येन कुरु प्रवीरा एवं रूपस्यैक्यहं मृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिदृज्वमेदम् मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिदृज्वमेदम् व्यपेतभिः प्रीतमानाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य प्रीतमानः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच श्रीभगवानुवाच सुदर्शमिदं रूपं दृष्टवानसि यन्मम सुदर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शिनकाङ्क्षिणः देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः